द्वादशस्कन्धः अथ द्वितीयोऽध्यायः फ्रॉम श्लोका 26 आरभ्य भवतो जन्म यावन्नन्दाभिषेचनम् एतद्वर्षसहस्रं तु शतं पञ्चदशोत्तरम् सप्तर्षीणां तु यौ पूर्वं दृश्येते उदितो दिवि दृश्येते उदितो दिवि तयोस्तु मध्ये नक्षत्रं दृश्यते समं तेनैतर्षयो युक्ताः तिष्ठन्ति अब्धशतं नृणाम् द्विजाकाले अधुना च आश्रिता मघाः विष्णोर्भगवतो भानुः कृष्णाख्योऽसौ दिवं गतः विशत्कलिर्लोकं पापे यद्रमते जनः यावत्सपादपद्माभ्यां स्पृशन्नास्ते रमापतिः तावत्कलिर्वै पृथिवीं पराक्रान्तुं न चाशकृत्
महर्षयः सप्त मघासु विचरन्ति प्रवृत्तस्तु कलिः द्वादशाब्दशतात्मकः यदा मघाभ्यो यास्यन्ति पूर्वाषाढां महर्षयः तदानन्दात् प्रभृत्येष कलिर्वृद्धिं गमिष्यति यस्मिन् कृष्णो दिवं यातः तस्मिन्नेव तदाहनि प्रतिपन्नं कलियुगम् इति प्राहुः पुराविदः दिव्याब्दानां सहस्रान्ते चतुर्थे तु पुनः कृतम् भविष्यति यदा नृणां मन आत्मः प्रकाशकम् इत्येष मानवो वंशो यथा संख्यायते भुवि तथा विच्छूद्र विप्राणां तास्ताज्ञेया युगे युगे तेषां नामलिङ्गानां पुरुषाणां महात्मनाम् मात्रावशिष्टानां कीर्तिरेव स्थिता भुवि
देवापि शन्तनोर्भ्राता मरुश्च इक्ष्वाकुवंशजः कलापग्राम आसाते महायोगबलान्वितौ कलेरन्ते वासुदेवानुशिक्षितौ वर्णाश्रमयुतं धर्मं पूर्ववत् प्रथयिष्यतः त्रेताद्वापरं च कलिश्च इति चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणिषु वर्तते राजन्नेते मया प्रोक्ता नरदेवास्तथा परे ममत्वं कृत्वान्ते हित्वे मां निधनं गताः भस्मसंज्ञान्ते राजनाम्नोऽपि यस्य च तत्कृते स्वार्थं किं वेद निरयो यतः सेयमखण्डा भूः पूर्वैर्मे पुरुषैर्धृता पुत्रस्य च पौत्रस्य मत्पूर्वा वंशजस्य वा
तेजोबन्नमयं कायं गृहीत्वात्मतया बुधाः तेजोबन्नमयं कायं गृहीत्वात्मतया बुधाः तेजोबन्नमयं कायं गृहीत्वात्मतया बुधाः महीममतया च उभौ हित्वा ते दर्शनं गताः ये ये भूपतयो राजन् भुञ्जन्ति भुवमोजसा कुलेन ते कृताः सर्वे कथा मात्रा कथासु च इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे द्वितीयोऽध्यायः। गोविंदा